दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतत्तं मिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षती नगराजशेखरसुते नाकालयानां पुरः कामाक्षि विपत्प्रशमने कारुण्यदाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन्नानन्द्यबीजनिते नाशीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमान न विभ्रमविधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णा तु मे किल्बिषं यं द्रष्टुं विहिते करग्रह स्वैरं कारयति स्मताण्डवविनोदानन्दिना तण्डुना क्षुण्णं धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे चक्षुषो मार्गं दर्शयतु प्रदीप इव ते ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलं हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहं स्वच्छैरेव विकस्वरैरुढुगनैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णातिशोभाभरम्